भद्रं वृक्षयेमाक्षभिजत्राय श्रीरङ्गयतुष्टुवागुं सत्सनो भिर्व्यसे महि देवहितं यदाय सदमिन्नु सरदोऽयं दिदेवाय द्राणचक्राजारसां ननूनां पुत्रासो यदभिदनो भवन्ति मानो मध्यारेकथा युर्गन्धोः यदितिर्द्यौरदितिरं दरिक्षमदितिर्माता सपिता सपुत्रः विश्वे देवा अदिदेवं यजनाय अदितिर्जातमदितिर्जनित्वं मद्यो शान्तिर्दरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि यतो यदा समीहसे ततो नो भयं कुरु सन्नः कुरु प्रजाभ्यो भयं न पशुभ्यः सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु नमः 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 गणाधिपतये नमः ध्यानं सुमुखश्चैकदन्तश्चाय कपिलो यजकर्णकालम्बोदरश्च विकटो विघ्ननाशो विनायकधूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजानन द्वादशतानि नामानि य पठे शृणुयाधवे विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्करेश्चैव विघ्नस्तस्य न जायते शुक्लां वर्धनं देवां शशिवर्णं चतुर्भुजां प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्तयेत विसिद्ध्यार्थसिद्ध्यार्थं पूजितो यत्सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोऽस्तुते सर्वदा सर्वकार्येषु नास्ति मङ्गलम् एषां हृदयस्थो भगवान् मङ्गलाय धनवारे तदेव लग्नं सोयिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदे स्मरामि लभस्तेषां जयस्तेषां कुतस्तेषां कराजय येषामिन्दे परस्यामो हृदयो जनार्दन यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धर तत्र श्रीविजयो भूते दुर्वाणीर्मतिर्मम अनन्यास्यन्तयन्तो मां देवजनावासने येषां नित्ययुक्तानां योगक्षेमं महम्यहमस्मृते सकलकल्याणं भाजनं यत्र जायते पुरुषं दमजं नित्यं भजामि शरणं हरिं सर्वेश्वरं कार्येषु त्रिभुवनेश्वर देवादिशन्दुना सिद्धिं ब्रह्मेशान जनार्दन विश्वेशं माधवं दुण्डीं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गंगा भवानी मणिकर्णिकां वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा विनायकं कुरु भानो ब्रह्म विष्णु महेश्वर
सरस्वती परं न्यादो सर्वकामार्थसिद्धये मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्ष मङ्गलाय तनोहरि मङ्गलं भगवान् शम्भो मङ्गलं मृगवध्वज मङ्गलं पार्वतीनाथ मङ्गलाय तनो शिव गं जितेन्द्रियं बोधिमतां वरिष्ठं वातात्मजं वानरयोग्यमोकं श्रीरामदूतं शरणं प्रपद्ये गुरुर्देवो महेश्वर गुरुर्साक्षात् परं ब्रह्म तस्मै श्रीगुरुवे नमः परिवालिकानां जितेन्द्रियाणां जदबोधनानां देशे च राष्ट्रे च कुले च ग्रामे करोतु सुमते भगवन् गणेश परमं तपः पितृमापूर्ते पूजन्ते सर्वदेवता नमः।